प्रेयर सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्। अपारि करुणा सिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्. ராமோதன்ட்ட எடுத்து வச்சிருக்கேன், இது முடிச்சிடலாம். ஒரு ஸ்லோகமா முடிச்சுட்டு பண்ணலாம். யார் ஆரம்பிக்கிறேன்? நான் ஆரம்பிக்கிறேன். ஸ்ரீபதிம் ஜனிபத்யாஹம் ஸ்ரீவத்சாங்கிதவக்ஷசம் ஸ்ரீராமோதந்தமாக்கியாசே ஸ்ரீவால்மீகி பிரகீர்த்திதம். சொல்லுமா? அப்படி நான் படிக்கிறேன், அது மேல படிங்க. மியூட்ல போட்டு வச்சிருக்கோம். புத்ரோ पुरा विश्रवसः पुत्रो पठितु। पुरा विश्रवसः पुत्रो रावणो नाम राक्षसः आसीदस्यानुजौ जास्ता कुम्भकर्णविभीषणौ जास्तां। पुरा विश्रवसः पुत्रो रावणो नाम राक्षसः आसीदस्यानुजौ जास्तां कुम्भकर्णविभीषणौ ते तु तीव्रेण तपसा प्रत्यक्षीकृत्य वेदसं वव्रिडे च वरानिष्ठान् अस्मादाश्रितवत्सलात्। रावणो मानुषतन्यैः अवध्यत्वं तदानुजः नित्येवदेवेक्षया निद्रां कुम्भकर्णो वृणीतः विभीषणो विष्णुभक्ति गौरे सद्गुणान्वितः तेभ्येतान् वरान् दत्त्वा तत्रैवान्तर्दते प्रभुः। रावणस्तु ततो गत्वा रणे चित्वा धनाधिपं लङ्कापुरीं पुष्पकं च नीत्वा तत्र अवसत्सुखम्। सर्वे प्रसादलनिवासिनः दशाननं समाश्रित्य लङ्कां च सुखमावचन्। मन्दोदरीमयसुतां परिणीय दशाननः तस्यामुत्पादयामास मेघनादाह्वयं सुतम्। रसां रसातलं चैव विजित्य स तु रावणः लोकामाक्रामयन् सर्वान् जहार च विलासिनीः। दोषयन् वैदिकं कर्म द्विजानर्तयति स्म सः आत्मजेन ततो युद्धे वासवं चाप्यपीडयत्। तदीयतरुरत्नानि पुनरानाय किङ्करैः स्थापयित्वा तु लङ्कायामवसच्च चिराय सः। ततस्तस्मिन्नवसरे विधातारं दिवोकसः उपगम्योचिरे सर्वं रावणस्य विचेष्टितम्। तदा कर्णयतुरैश्चाकं प्राप्य दुःखो ददेस्तडम् दुष्टावच ऋषिकेशां विधाता विवसैस्वहैन्। आविर्भूयात् दैत्यारिः प्रपच्च स पितामहं किमर्थम् आगतो असि त्वं साकं देवगणैरिति। ततो दशाननात् पीडाम् तस्मै न्यवेदयन्
तच्छ्रुत्वा वाच दातारं हर्षयन् विस्तरश्रवाः अलम्बयेनात्मनो अयलम्बयेनात्मयोनि गच्छ देवगणैः सह अहं दाशरथी भूत्वा हनिष्यामि दशाननम् आत्मां सैच्च सुरा सर्वे भूमौ वानररूपिणः गते चायेरन्मम साहाय्यं कर्तुं रावणनिग्रहे एवमुक्त्वा विधातारं तत्रैव अन्तर्दधे प्रभुः पद्मयोनिस्तु गीर्वाणैः समप्रायात प्रहस्तदिः अजीजनत्तदशक्ति वालिनं नाम वानरम् सुग्रीवमपि मार्ताण्डौ हनुमन्तं च मारुतः पुरैव जनयामास जाम्बवन्तं च पद्मजः एवमन्ये च विभूताः कपिन जनयन् बहून् ततो वानरसङ्घानां बालिः परिवृढोऽभवत् अभिवीर अखिलैः साकं किष्किन्धामध्युवासित आसीत् दशरथो नाम सूर्यवंशो अधपार्थिवः पार्यास्तिस्तरोऽपि लब्ध्वा चातुर्देवेन सन्ततिम् ततः सुमन्त्रा वचनात् ऋष्यशृङ्गं च भूपतिः आनीय पुत्रकामेष्टिम् आरेवे स पुरोहितः तथा अग्निरुचितः कश्चित् गृहीत्वा पायसं चरोम् एतत् प्राशय पत्ने त्वम् इत्युक्त्वा अदन्यपायसः तत् गृहीत्वा तदो वासौ पत्नी प्राशयत् उत्सुकः द्राक्षनादीव विदुपाकर्पम् अधारयन् पूर्णकाले अथ कौशल्य सज्जनाम्भोज भास्करम् अजीजनत् रामचन्द्रं कैकेयी भरतं तथा ततो लक्ष्मण शत्रुघ्नो सुमित्राजीजनसुतो अकारयित्वा तेषां जातकर्मादिकं द्विजैः ततो वप्सिरे अन्योन्यम् नक्षत्वारैर्वते सक्लासविद्यासु नैपुण्यम् अपि लेपिरे तदह कदाचिदागत्य विश्वामित्रो महामुनिः ययाचे यज्ञरक्षार्थं रामं शक्तितरोपमम् वशिष्ठवचनाद् रामं लक्ष्मणे समन्वितं वृक्षे नृपतिस्तस्य कौशिकस्य करे ददौ त्वं गृहीत्वा ततो गच्छन् फलामतिफलां तदा अस्त्राणि सहस्राणि संस्राणि ताम्याम् उपदिष्टे च सः अस्त्राणि च समग्राणि
ताभ्याम् उपदिदेश सः अस्त्राणि सहस्राणि समग्राणि समग्राणि ताम्याम् उपतिवेशसः ताभ्याम् उपदिदेश सः ताभ्याम् उपवेति देशसः उपदिदेश सः उपतिदेशसः गच्छन् सहानुजो रामः कौशिकेन प्रचोदितः ताटकाम् अवदीद्वान् लोकपीडन तत्पराम् ताटकाम् अवधीमान् लोकपीडन् तत्पराम् ताटकामवधीद्वान् लोकपीडन तत्पराम् धीमान अवधीतिमान् ताटकामवधीतिमान् लोकपीडन तत्पराम् तथा सिद्धाश्रमं प्राप्य कौशिकः सह राघवः अघ्वरं च समारेभे राक्षसा च समागमन् राघवस्तु ततो पुत्रेण क्षिप्त्वा मारीचमर्णवे सुबाहुप्रमुखान् हत्वा यज्ञं चापालयन्मुनैः कौशिकेन ततो रामो नीयमानः सगानुजः अहल्या शापनिर्मोक्षं कृत्वा सम्प्राप मैथिलम् जनकेनार्चितो रामः कौशिकेन प्रचोदितः सीतानिमित्तमानीतं भभज धनुरेश्वरम् ततो दशरथं सुदैहि आलाप्यं शीलाधिपः रामस्दिव्य तदस्तेभ्यः सीतायाः कन्यका तदौ रामादिव्यस्तदस्तेभ्यः सीतायाः ततस्तुतेभ्यः तदस्तेभ्यः करेक्ट् मैडम् रामादिव्य तदस्तेभ्यः सुतेभ्यः सुतनक पय्यन् सन् ததஸ்தேபியக தான் இருக்கு மேடம் என்ன இருக்கு சுதேபிய இல்லையா இல்ல ததஸ்தேபியக தான் இருக்கு ராமாதிவ்ய ததஸ்தேபியக சீதாத்யாக கன்யகா ததோ ஓகே சரி नेक्स्ट बोल तदो गुरुनियोगेन कृतो दुद्वाह जगानुजः राघवो निर्ययो तेन जनकेनारुमानितः बुक् रामादिभ्य ततस्तेभ्य போட்டுருக்கு ஆனா தேபிய சுதேபிய அதுதான் அவ எல்லாரும் இல்லாட்டா சுதேபிய சன்ஸ் எல்லாரும் பையங்க ஓகே ததா கர்ணधनुर्भङ्गम् आयान्तं रोच भीषणं विजित्य भार्गवं रामम् अयोध्यां प्राप राघवः तदक्षर्भजनानन्दम् पूर्वानैतेष्टितैः ताम् अद्युवासकाकुत्सः सीतया सखिता सुखम् इति रामोदन्ते बालकाण्डकसमाप्तः अथ अयोध्याकाण्डः एतस्मिन्नन्तरे हेगं मातुलस्य युधाजितः प्रययो भरतः प्रीतः शत्रुघ्नेन समन्वितः
ततः प्रकृतिभिः साकं मन्त्रयित्वा स भूपतिः अभिषेकाय रामस्य समारेभे मुदान्वितः। कैकेयितुमहीपालं मन्दरादूषिताशया वरद्वयं पुरा दत्तं यया चेतस्य शङ्करम्। वनवासाय रामस्य राज्यात्यै वरदस्य च तस्या वरद्वयं कृच्छम् अनुज्ञे महि अनुजज्ञे महीपतिः अनुजज्ञे महीपतिः। रामं तदेव कैकेयी वनवासाय चादिशत् अनुज्ञाप्य गुरून् सर्वान् निर्ययो च वनाय सः। दृष्टं तं निःसदं सीता लक्ष्मणश्च अनुजग्मतुः तं त्यज्य सत्परत्पग्रहान् सर्वे पौराक्ष अनुयोद्धृतम्। अनुययोर्धृतम् पौराक्ष अनुयोद्धृतम् अनुययोर्धृतम् अनुययोद्धृतम्। वञ्चयित्वा कृशान् पौरान् निद्राणानिति राघवः वाह्यमानां सुमन्त्रेण रथमारुह्य सागमत्। सिंहबेरपुरं गत्वा गङ्गाकुले अथ राघवः गुहेन सकृतस्तत्र निशामे कामुवास च। सारथिं सन्निमन्त्राप्तौ सीता लक्ष्मणसंयुतः गुहेन नीतया नावा सन्ततारसजाग्विने। भरद्वाजमुनिं प्राप्य तं नत्वा तेन सत्कृतः राघवस्तस्य निर्देशात् चित्रकूटे अवतत् सुखम्। अयोध्यां तु ततो गत्वा सुमन्त्रशोकविह्वलः राज्ञे न्यवेदयत् सर्वं राघवस्य विचेष्टितम्। तदा कर्णय सुमन्त्रोक्तं राजा दुःखविमूढतिः राम रामेति विलपन् देशं त्यक्त्वा दिवं ययौ। मन्त्रिणस्तु वसिष्ठोक्त्या देहं संरक्षय भूपतेः दूतैरानाय मायासु भरतं मादुलालयात्। दूतैरानाय यामासुः भरतं मातुलालयात्। दूतैरानाय यामासुः भरतं मातुलालयात्। भरतस्तु मृतं श्रुत्वा पितरं कैकेय्यगिरा संस्कारादिचकारस्य यथाविधि सहानुजः। अमात्यमानोऽपि राज्याय भरतस्तदा वनायैव जयो रामम् आनेतुं वा नाकरैस्तः। गत्वा चित्रकूटस्थं रामं शिरजटाधरं ययाचे रक्षितुं राज्यं वसिष्ठाद्यैः सह। वसिष्ठाद्यै द्विजैः सह
चतुर्दश समानेत्वा पुनरेष्याम्यहं पुरीम् इत्युक्त्वा पादुके दत्त्वा तं रामं प्रत्ययापयत् गृहीत्वा पादुके तस्मात् वरदो दीनमानसः नन्दिग्रामे स्थितस्ताभ्यां ररक्षस वसुन्धराम् राघवस्तु गिरे तस्मात् गत्वा त्रीं समवन्तत् तत्पत्नी तु तदा सीतां भूषणैः स्वैरभूषयत् उषित्वा तु निशामेकाम् आश्रमे तस्य राघवः विवेश्य दण्डकारण्यं सीता लक्ष्मण संयुतः इति श्रीरामोदन्ते अयोध्याकाण्डः समाप्तः। अतारण्यकाण्डः व्रजन् वनेन काकुत्स्थो विराजं विधिचोदितं सदारमनुजम् आत्मानं हरन्तम् अवदित्तदा शरभङ्गाश्रमं प्राप्य स्वर्गतं तस्य वीक्ष्य सगः प्रदिज्ञे राक्षसानां वधं मुनिभिरर्चितः शरभङ्गाश्रमं प्राप्य स्वर्गतिं तस्य वीक्ष्य सः तति यज्ञे राक्षसानां वधं मुनिभिरर्चितः। शरभङ्गाश्रमं प्राप्य स्वर्गितं तस्य वीक्ष्य सः प्रतिज्ञे राक्षसानां वधं मैडम स्वर्गतिं तस्य वीक्ष्य सः प्रतिज्ञे राक्षसानां वधं मुनिभिरर्चितः तस्मात् गत्वा सुतीक्ष्णं च प्रणमयानेन पूजितः अगस्त्याश्रमं प्राप्य तं नमाम रघुत्तमः। रामाय वैष्णवं चापं केन्द्रं दोनियुगं तदा ब्राह्मं शास्त्रं च कङ्कं च प्रदतो कुम्भसम्भवः तदग सगच्छन् काकुत्स्थः समागम्य जटायुषं वैदेह्या पालनायेनं श्रद्धते पितृवल्लभम् तथा पञ्चवटीं प्राप्य तत्र लक्ष्मणेन निर्मितां पर्णशालाम् अध्युवास सीतया सहितः सुखम्। तत्राम् एकदा रामं वौव्रे शूर्पणखापिका तन्निरसा लक्ष्मणं च वव्रेसो अभिनिराकरोत् राममेव तदो वव्रे कामार्ता कामसन्निभं पुनश्च स्वीकृता तेन सीतामप्यधृता द्रवतृषा सीतामप्यद्रवतृषा लक्ष्मणेन ततो रोषात् प्रतश्रवणनासिका सा तु गत्वा जनस्थानं खरायेतन्यवेदयत् तदा कर्णे करस्कृतो राघवं हन्तुमाययो दूषणात्रिशिरो मुख्ये यादुदानैः समन्वितः तत्क्षणं लक्ष्मणे सीतां निधाय
रघुनन्दनः वरं सहानुगं तं के यथा लघु विक्रमः ततः शूर्पणखा गत्वा लङ्कामशोकसमन्वितः न्यदेयन् रावणाय वृत्तान्तं सर्वमादितः तच्छ्रुत्वा रावणसीताम् हन्तुं कृतमपि तथा मारीचस्याश्रमं प्राप्य साहाय्ये तमसोदयत् सोऽपि स्वर्णमृगो भूत्वा सीतायाः प्रमुखे अचरत् सा तु तं मृगमाहर्तुं भर्तारं समयाचत नियुज्य लक्ष्मणं सीतां रक्षितुं रघुनन्दनः अन्वगच्छत् मृगं तूर्णं द्रवन्तं काननान्तरे विख्यातसमृतं रामः स निजं रूपम् आश्रितः आसीतो लक्ष्मणेत्येवं रुदान् प्राणान् समत्यजत् ये तदा कर्णय वैदेह्या लक्ष्मणसोदितो वृषं तत्राक्षं देवताः प्रार्थ्य प्राययो राघवान्तिकम् तदन्तरं समासाद्य रावणो यतिरूपधृत् सीतां गृहीत्वा प्रययो गगनेन मुदान्वितः ततो जडायुरालोक्य नीयमानं तु जानकीं प्रहारश्रावणं प्राप्य तुण्डपक्षनखैर्दृशम् चित्वैनं चन्द्रहासेन पादयित्वा च भूतले क्रीत्वा रावणः सीता प्राविशन्न जमन्तिरम् प्राविशन् जपमन्दिरम् प्राविशन् निजमन्दिरम् गृहीत्वा रावणः सीतां प्राविशन् निजमन्दिरम् अशोकवनिना मध्ये सन्ताप्य जनकात्मजां रावणो रक्षितुं चेना नियोजन निशाचरिः हत्वा रामस्तु मारीचम् आगच्छन् अनुदेरितां वार्ताम् आकर्ण्य दुःखार्तः पर्णशाला उपागमत् अदृष्ट्वा तत्र वैदेहीं विचन्वानो वनान्तरे सहानुजो घृतराज्यं छिन्नपक्षं तदर्शसः सहानुजो घृतराजं छिन्नपक्षं ददर्शसः सहानुजो घृतराज्यं छिन्नपक्षं तदर्शसः तेनोक्त्वा जानकी वार्तां श्रुत्वा पश्चामृतं च तं दग्ध्वा सहानुजो रामः चक्रे तस्योदकक्रियाम् आत्मनो अपि वहं
पश्चात् पूर्वतीं पतिलक्ष्मणः अयोमुखीं सकारात् कुत्रश्रवणनासिकाम् गृहीतौ तौ कबन्तेन भुजो तस्य न्यकृन्ततां तदस्तु याचितो तेन सतेहं देहदुष्टातौ ततस्तु याचितौ तेन तद्देहं देहतुतश्चतौ ततस्तु याचितो तेन ततेहं देहतुष्टदौ देहतुष्टतौ स तु दिव्याकृतिर्भूत्वा रामं चेतोपलब्धये सुग्रीवमरिष्यमुखस्थं याहित्यक्त्वा दिवं ययो तदप्रीतो रघुस्तेष्ठः सर्वपर्याश्रमम् अव्ययात् तदा अभिपूजितः पश्चात् पम्पां प्राप्त स लक्ष्मणः रामतुण्डारण्यकाण्डः समाप्तः अथ किष्किन्धाकाण्डः हनुमानदसुग्रीव निर्दिष्टो रामलक्ष्मणौ प्राप्य श्रुत्वा तु वृत्तान्तं केन तौ ततो रामस्य वृत्तान्तं सुग्रीवाय निवेद्य सः सख्यं च कारयामास तयोः पावकसन्निधौ प्रदक्षे ततो रामो हनिष्यामिति वादिनं दर्शयिष्यामि वैदेहीम् इत्यन्येन स संश्रुतम् सुग्रीवेण अथ रामाय भ्रातृवैरस्य कारणं निवेदितम् अशेषं च बलाधिक्यं च तस्य तत् तत्क्षणं दुन्दुभे कायं सुग्रीवेण प्रदर्शितं सुदूरं प्रेषयामास पादाङ्गुष्ठेन राघवः पुनश्च दीक्षास्तुं तेन सानां सप्तरकोत्तमः वाणेनैकेन सिद्धेत शास्त्रं तस्यान् अनुसङ्ख्यया किष्किन्धां प्राप्य सुग्रीवः ततो रामसमन्वितः जहर्जातीव सङ्कृष्ट कोपयन् वानराधिपम् बाले निष्क्रम्य सुग्रीवं समरे पीडयद्भृशं सोऽपि संभग्न सर्वाङ्गः प्रादवत् राघवान्तिकम् युधस्तिग्नस्य रामेण पुनरेव सवादिनं रणाय रणाय अग्वयत् क्षिप्रं तस्थो रामस्तिरोर्हितः क्षेममाली तदो वाली तारया अभिहितं हितं निरस्य कुपितो प्रात्रा रणं चक्रे सुदारुणम् आनेन वालिनं रामो नीत्वा भूमोऽन्यपातयत् सोऽपि राम इति ज्ञात्वा देहं त्यक्त्वा दिवं ययो पश्चात्तपन्तं सुग्रीवं समाश्वास्य रघोत्तमः वानराणामधिपतिं चकारस्थितवत्सलः
ततो माल्यवतः पृष्ठे रामो लक्ष्मणः संयुतः उवाच चतुरो मासान् सीता विरह दुःखितः अथ रामस्य निर्देशात् लक्ष्मणो वानराधिपम् आनय प्लवगैः सार्धम् हनुमत्प्रमुखे गिरिम् सुग्रीवो राघवं दृष्ट्वा वसनास्तस्य वानरान् नयेयुं सीताम् अन्वेष्टुम् आशास्तु तत्पृष्ट्वपि तदो हनुमतः पानौ तदो रामो अङ्गुलीयकम् विश्वासाय तु वैदेह्याः तद्गृहीत्वा च निर्ययौ ततो हनुमत्प्रमुख वानरा दक्षिणां देशं गत्वा सीतां विचिन्वन्तः पर्वतं विन्ध्यमाप्नुवन् समयातिक्रमात् तत्र चक्रचक्रुः प्रययोपवेशनं ते अत्र सम्पादीना प्रोक्तां सीता वार्तां च शुश्रुवुः ततः प्रापुरुदन्वन्तम् अङ्गदात्याः प्लवङ्गमाः तं विलङ्घयितुं तेषां न भवतः श्रमः कच्चिद्भवत् समः शमः कच्चिद्भवत् समः पढ़ेगा माँ ओके प्रभाव प्रशंसाभिः तदा जाम्बवद्भुक्तिभिः संवर्धितो महेन्द्राद्रिम आरुरोहानिलात्मजः इति श्रीरामोदन्ते किष्किन्धाकाण्ड समाप्तः सुन्दरकाण्डः अभिवाद्यात् सकलान् अमरान् भवनात्मजः पुप्लुवे सगिरेस्तस्मात् विलङ्कयितुमर्णवम् समुलङ्क्य मैनाकं सुरसामभिवाद्य च निहत्य संसिंहां नित्या पारं प्रापमौ सिंहिकां नित्या पारं प्रापमहोददेः लङ्कादिदेवतां जित्वा तां प्रविश्यानिलात्मजः सीतां विचिन्वनाद्राशीत् निद्राणं निशिरावणम् अवश्यं तत्र वैदेही विचिन्वान् ततः अशोकवनिकां गत्वा सीता खिन्नां ददर्श सः पादपं कञ्चिदारुह्य तत्फलाशैः सुसंवृतः आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् रावणस्तु तदा अभ्येत्य मैथिलीं वदनादितः भार्या भव ममेत्येवं बहुधा समयाचत अहं स्वतनहानक्ष्याम् एषा तं निराकरोत् काममन्युपरिदात्मा रावणो अथ गृहं ययौ गते तु रावणे सीतां प्रलपत्नीं च मारुतिः
उत्तवास रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम्। प्रलपन्तीं गते तु रावणे सीतां प्रलपन्तीं स मारुतिः। गते तु रावणे सीतां प्रलपन्तीं च मारुतिः उक्त्वा रामस्य वृत्तान्तं तदतो चाङ्गुलीयकम्। तत्समादाय वैदेही विलप्य च वृषं पुनः चूडामणिं ददौ तस्य करे सा मारुतेः प्रियम्। मा विषादं कृता देवी राघवो रावणं रणे हत्वा तं निश्येतयेनाम् आश्वास्य स विनिर्ययो। नीतिमांसोऽपि सञ्चित्य भवन् च पवनं च तत् अक्षातिनी च रक्षार्ति बहून् समरे अवधीत्। ये बभञ्जोपवनं च तत् भवंशोपवनं च तत्। तत शक्रजिता युद्धे बद्ध पवननन्दनः प्रतापं रघुनाथस्य रावणाय न्यवेदयत्। ज्योतिपितलाङ्कूलः तातु लङ्काम् अशेषतः त्यक्त्वा सागरमुत्तीर्य वानरान् समुपागमत्। स गत्वा वानरैः साकं राघवायात्मना कृतं निवेदयित्वा सकलं ततो चूडामणिं च तम्। इति श्रीरामोदन्ते सुन्दरकाण्डः समाप्तः। अथ युद्धकाण्डः अथासङ्ख्यैः कपिगणैः सुग्रीव प्रमुखैः सह निर्ययो राघवस्तूर्णं तीरं प्राप महोदधेः। तदा विभीषणो प्राप्य त्यक्त्वा रामम् उपागमत् लङ्काधिपत्ये अभ्यषिञ्चेत् एनं रामो हरिमर्दनः। उक्तमार्गः सुमद्रेण तत्र सेतुं नलेन सह कारयित्वा तेन गत्वा सुवेलं प्राप पर्वतम्। ततो राघवनिर्दिष्टाः नीलमुख्याः प्लवङ्गमाः रुरुदुः सर्वतो लङ्कां वृषपाशानपानयः। रावणस्य नियोगेन निर्गतान् युधिराक्षसान् प्रहस्तान् हत्वा नेतुस्ते सिंहविक्रमाः। सुग्रीवश्च हनुमांश्च तथा राघवलक्ष्मणौ राक्षसान् सुबहून् युद्धे जत्नूर्भीमपराक्रमाः। रावणेस्तु ततो अक्षेत्रे समरे रामलक्ष्मणौ ननाह नागपाशेन नागारिस्तो व्यमोचयत्। रावणो अपि ततो युद्धे राघवेन पराजितः कुम्भकर्णं प्रबोध्याशु रामं हन्तुं नययुङ्क च। ततो वानरसङ्गांश्च पक्षयन्तं निशाचरम् येन्द्रेणास्त्रेण रामो अपि निजगानरणे मृसम्। ततो रावणसन्दिष्टो देवान्तक नरान्तकौ हनुमदङ्गदाभ्यां तु निहन्तो रणमूर्ध्नि। तदाधिगायमायान्तं रथमारोह्य वाहिनीम् अर्चयन्तं महाकायं लक्ष्मणाक्षावधिक्षरैः।
ततो रावणसंतिष्ठः चक्रजित् राघवौदणे ब्रह्मास्त्रेण च तौ बद्ध्वा वानरांश्च अवदीच्छरैः अथ जाम्बवन्तो वाक्यात् गत्वा चौषधी पर्वतं मारुति चौषधी तत्र अदृष्टा कोपं चकार सः सुन्दरं तं समुत्पाट्य गृहीत्वा पुनरागतः तासां कन्देन वै सर्वान् राघवादीन जीवयत् रावणः कबीर्भीतग्धा भूरिं वीक्षय कृशान्वितः न्ययुङ्गकुम्भकर्णस्य पुत्रो हन्तुं च राघवौ अथादयन्तो तस्थैन्यं वीक्ष्यतो बलशालिनो कुम्भं रोमो अवधीत्वाणैः निकुम्भं चात्मजौरवेः तदा करात्मजं तेन रावणेन प्रचोदितं पीडयन्तं कवीन् बाणैः जघानास्त्रेण राघवः तदः संदप्तहृदयो रावणो युद्धदुर्मदं प्रचोदयामास सूतं युद्धे हन्तुं च राघवौ नगरानिर्ययो तूर्णम् इन्द्रजित्समितिञ्जयः माया सीता विनिक्षिप्य सर्वेषां मोहनाय बहिः वानरेश विपश्यतु हनुमत्प्रमुखेषु जघान सीतां कङ्केन शितेन समितिञ्जयः युद्धं त्यक्त्वा ततः सर्वे वानरैः स परिवृतः दुःखितो हनुमां तत्र यत्र रामे रामो अव्रजल्लहु उपगम्याब्रवीत् रामं हनुमान् निखिलं तदा श्रुत्वा वृत्तान्तम् अखिलं रामो मोहम् अवाप सः विभीषणो अजसम्प्राप्य दृष्ट्वा रामं च मूर्छितं विषण्णान् वानरान् वाचा सान्त्वयन् निजमब्रवीत् मिथ्या विषादं संयत्य जगन्नायकः संत्यज्य जगन्नायक हे प्रभो शृणु मे अभिहितं वाक्यं ध्यात्वा रावणिमानसम् दुरात्मना कृता माया राक्षसेन्द्रसुतेन वहि निकुम्भिलायां होमं तु कर्तुं तेनाधुना किल लक्ष्मणं प्रेषयाच्छैव मया सह कृते होमे तत्र रिपुः अजेयो भवति ध्रुवम् उवाच रामः सौमित्रीं राक्षसेन्द्रसुतं जहि गच्छेति शीघ्रं सुकृता रावणस्यानुजेन सह लक्ष्मणस्तु तदा रामं
आमन्त्र्य स विभीषिणः निकुम्भिलां प्रापतूर्णम् इन्द्रजित् यत्र वर्तते। अदर्शयातृपुत्रं धर्मात्मा स विभीषणः लक्ष्मणो मेतयामास राक्षसांक्षरैः संशयैः कृत्वा चित्रं तत्र युद्धं येन्द्रेणास्त्रेण वैररुषा चिरचित्तेत सौमित्रिः तद्दशाननसुतस्य हि सुतस्य वधं श्रुत्वा रावणशोककर्षितः नष्टधैर्यो विहलाङ्गो विधलापाकुलेन्द्रियः निरर्थकं तु मञ्चन्मय जल्पितं स निरर्थकं येनाहम् अद्य पश्यामि हतमिन्द्राजितं रणे गतो असि हतः सुर मानुषेण पदातिना राज्यात् भ्रष्टेन दिनेन त्युक्त्वा मां पुत्र जीवितम् इन्द्रं जित्वा तु तं बद्धा लङ्कमानीय वैबलात् अकौरवस्त्वं प्रतापेन कारागृहनिवासिनम् मोचयामास ब्रह्मत्वां सांत्वयित्वा अमरातिपं दातृत्वं कुत्र मां त्यक्त्वा खलो अद्य सुदुरासतः किं करिष्याम्यहं पुत्र गच्छामि बदाधुना नय मां यत्र गन्तासि तत्र तेन विलम्बनं लोकेषु तत्समो नास्ति तादृशस्य पिता अस्मि अहम् इत्याशया स्थितं पुत्र गर्वितेन मया अत्र हि धूम्राक्षो वज्रदं चक्ष्य कुम्भकर्णप्रतापवान् राक्षसानि कथा सर्वे प्रहसत्प्रमुखा अपि अनादृत्य तु तान् सर्वान् राक्षसान् प्रहृतानपि अवष्टम्प्य बलं पुत्र बलं पुत्र सुखेनावस्थितं तव इत्येवं बहुधा तत्र विलप्य स तु रावणः अन्तर्नियम्य दुःखानि कोपं चक्रे सुदारुणम् रथं सुदममाग्नि त्वं क्षिप्रं कुरुजयेशिनः रामं स लक्ष्मणं हन्तुं निर्गमिष्याम्यहं गृहात् इत्युक्त्वा रथमारुह्य शीघ्रं सारथिवाहितं रामेण सह सङ्गम्य युद्धं चक्रे सदारुणम् ततो मातलिना नीतं रथमेन्द्रं समारुहन् रराज रामो धर्मात्मा युध्यस्तो यथा रविः
सकारयुक्तं सुमिलं सुमूलं देववृन्दे च पश्यति सीताहरणहरणाद्रा गोपद्रामो धर्मभृतां परः अथागस्त्यस्य वचनात् रावणं लोककण्टकं चथान रामो लक्ष्मीवान् ब्रह्मेणास्त्रेण तं रणे मन्दोदरी वदं श्रुत्वा भर्तुः प्रियतरश्च च विललापरणं गत्वा कुररीव वृषातुरा विभीषणो अधरामेण सन्तिष्ठः सह राक्षसैः सकारदहनं तस्य रावणस्य कदायुषः अथाग्निवचनात् सीतां रामो वीक्षय सुनिर्मलां सन्तिष्टो देववृन्दैश्च जग्राह पितृसन्निधौ तवेव युक्तं कर्मेतत् सर्वलोकभयङ्करं तद्वेदेय कृते राम सा तु लक्ष्मीर्भवान् स्वभुः इत्येवं देवसंख्यश्च मुनिभिः अभिपूजितः लक्ष्मणश्च सुदोषात् रामो विश्वस्य माययौ विभीषणस्य धर्मात्मा सत्यसन्ध उदारितिः कारयामास लक्ष्मीवान् अनुजेनाभिषेचनम् तथा पुष्पकमारुह्य सह मित्रे जगत्पतेः भार्यानुजाभ्यां सहितः किष्किन्धां प्राप राघवः किष्किन्धामनलाय सर्वाः कपीनां योषितप्रियाः सीताकृतकलान् पुष्पं विमानं स समारुहत अथ दाशरथीः श्रीमान् भरतं दृष्टमिच्छया भरद्वाजाश्रमं प्राप्त तत्र तेन निवारितिः भरतस्यान्तिकं रामः प्रेषयामास मारुतिं रामस्य दर्शनात् बन्नि प्रवेशं काङ्क्षतो वृषम् तत्र तेन मुनीन्द्रेण सानुजसमकृतृणा सन्तोष विविशेनाय रामो विधिपूजितः रामो अथ सह संगम्य भरदेनारितादिना अयोध्यां प्राविशत्पूर्णं नन्दितः अथ अयोध्यानिवासास्ते जनाः सर्वे अपि तोषिताः अभिगम्य ब्रुवन् रामं धन्या वयमिति धृतम् तातकास्तु वदन् दृष्ट्वा मयूराक्षयदाक्षिणुशिशून् आसाद्यमारसश्रोषां तदा प्रापुर्जना भुवि अथ अभिषेकं रामस्य वसिष्ठाद्या मुदान्विताः
सहिता मन्त्रिभिचक्षुः बसवो वाससंयता अभिषेकोत्सवे सर्वे सुग्रीवाद्याः कपीश्वराः यथार्हं पूजिता चासन् त्रिगन्धाम्बरभूषणैः त्रिशिक्ष्यमुक्तहारेण सीतया हनुमान्वितं पूजितस्य तदा लेभे यदा सीतावलोकने विशिष्य मुक्ताहारेण सीतया हनुमान्मुतं भूषितश्च तदा अदाव पडिचालो सर्वासां वानरीणां च अदा पडिकनु सर्वानरीणां च कौसल्या पुत्रवत्सला भूषणैर्भूषयामास वस्त्रचन्दन कुङ्कुमैः नामाख्यात सर्वेऽपि सुग्रीवादिप्लवङ्गमाः किष्किन्धां लेभिरे कृष्टात् श्रीरामविरहातुराः अधिपस्तो दीर्घजीवी लंका समरसाधकः अनुज्ञातः रामेण लंकां प्राप्य विभीषणः सिंहासनं प्राप्य पितुः सहासनं प्राप्य सिंहासनं प्राप्य पितुः सिंहासनं प्राप्य भ्रातृभिः सहितोऽनन्तः विरराजरथा रामो यथा विष्णुविष्टपे लक्ष्मणानुमते रामो योगराज्यं तु दत्तवान् भरताय प्रमेयाय प्राणात् प्रियतराय सः सत्वारस्य महात्मानः स भार्या रघुसप्तमः के सदारो मत्यता चन्द्रः तदा रेजुस्वपत्तने इति श्रीरामचन्द्रयुद्धकाण्डः समाप्तः अथ उत्तरकाण्डः राजा पर्यगिरीदेव भार्यां रावणदूषिताम् इत्यज्ञवादेन रामस्तत्याज मैथिलीम् तद्विदित्वा वाल्मीकिः आनीयेनां निजाश्रमम् अन्तर्वत्नी समाश्वास्य तत्रेवावासय सुखम् शिशुभिः प्रार्थितश्चात् राघवस्य नियोगतः शत्रुघ्नो लवणं युद्धे निसद्येनानपालयत् रामे हेममयीं पत्नीं कृत्वा यज्ञामिदन्विता आनीय ससूतां सीतां तस्मै प्राचोदसोतदौ शङ्खयमाना पुनश्चैवं रामेण जनकात्मजा भूम्या प्रार्थितया दत्तं विवरं प्राविवेश सा अध रामस्य निर्देशात्
बौधैः सह नियोगसः नियम्य सरयूतीर्थे देहं त्यक्त्वा दिवं ययुः तदो भरत शत्रुघ्नो निजं रूपम् अवापतुः रामोऽपि मानुषं देवं त्यक्त्वा दामविशत्स्वकम् श्रीरामो दन्तमाख्यातम् इदं मन्दधिया मया समीक्ष्यति पुण्ये सद्भिः संशोध्य परिगृह्यताम् यस्तदा शरदि भूत्वा रणे हत्वा स रावणं ररक्ष लोकान् वैकुण्ठः तं मां रक्षते चिन्मयः इति रामो दन्ते उत्तरकाण्डः समाप्तः इति रामो दन्ते समाप्तम् वेरी गुड गुड ಜಾಸ್ತಿ ಆಯ್ತು ಅವರು 8 ನಿಮಿಷ ಜಾಸ್ತಿ 10 ನಿಮಿಷ ಜಾಸ್ತಿ ಆಯ್ತು ரொம்பலாம் ஆகலையா ಓಕೆ ಪರವಾಗಿಲ್ಲ ಓಕೆ ಥ್ಯಾಂಕ್ ಯು ಮೇಡಮ್ ಪ್ರಜಾಭ್ಯಾಃ ಪರಿಪಾಲಯಂತಾಂ ನ್ಯಾಯೇನ ಮಾರ್ಗೇಣ ಮಹಿಷಾಃ ಗೋಬ್ರಾಹ್ಮಣೇಭ್ಯಃ ಶುಭಮಸ್ತು ನಿತ್ಯಂ ಲೋಕಾಃ ಸಮಸ್ತಾಃ ಸುಖಿನೋ ಭವಂತು ಲೋಕಾಃ ಸಮಸ್ತಾಃ ಸುಖಿನೋ ಭವಂತು थैंक यू मैडम धन्यवाद मैडम धन्यवाद थैंक यू நல்லா இருக்கு அது பிரிண்ட் கம்மியாயிடுச்சு இப்பெல்லாம் அந்த புக்ல அதனால கொஞ்சம் கஷ்டப்பட்டு பிரிண்ட் கம்மியாயிடுச்சு புக்ல பிரிண்ட் அப்புறம் அந்த பிராக்டிஸ் இல்லையா அதனால இப்படி ஆயிடுச்சு கொஞ்சம் பிரிண்ட் நல்லா இருந்தா படிச்சிடலாம் பிரிண்ட் இல்ல சரியா ஆமா